रीत्याचन श्रीमान्नो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् साङ्ग्रहण्येष्ट्या यजते इमाम् जनतागम् सङ्गृह्णानेति द्वादशारत्नेरशना भवति 12 मासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वे मुञ्जाः ऊर्ध्वमेवावरुन्धे चित्ता नक्षत्रम् भवति चित्रम् वा एतत्कर्म यदश्वमेधः समृद्धि ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वव्याधिनिवारणाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। श्री धन्वन्तरे परिपूर्णानुग्रह कृपा कटाक्ष बल सिद्धिरस्तु आरोग्य दृढकायता सिद्धिरस्तु।